नमस्ते जगद्धात्रिसद्ब्रह्मरूपे नमस्ते हरोपेन्द्र दात्राधिवन्दे नमस्ते प्रपन्नेष्ट दानैगदक्षे नमस्ते महालक्ष्मी कोलापुरेशी विधिकृतिवासा हरिर्विश्वमेध सृजत्यतिपादि यत्तत्प्रसिद्धं कृपालोकन देवदेशक्तिरूपे नमस्ते महालक्ष्मिकोलापुरेशी त्वया मायया व्याप्तमेदल् समस्तं धृतं लीयसे देवि कुक्षौ हि विश्वम् स्थितां बुद्धिरूपेण सर्वत्र जन्तौ नमस्ते महालक्ष्मि कोलापुरेशी यया भक्तवर्गाहिलक्ष्यन्दे त्वयात्र प्रकामं कृपा पूर्णदृष्ट्या अदोगीयसे देवि लक्ष्मीरिदि त्वम् नमस्ते महालक्ष्मि कोलापुरेशी पुनर्वाक्पडुत्यादिहि नाहि मूका नरस्तैर्निकामं खलु पार्थयिषेयत् निजेष्टाप्तयेत्तश्च मूकाम्बिकत्वं नमस्ते महालक्ष्मि कोलापुरेशी यद्वैतरूपात् परब्रह्मणस्त्वं समृद्धा पुनर्विश्वलीलोद्यमस्ता तदा गुर्जनस्त्वं च गौरीं कुमारिं नमस्ते महालक्ष्मीकोलापुरेशी हरेशादिदेहोततेजोमय प्रसुरश्चक्रराजा व्यलिङ्गस्वरूपे महायोगिकोलर्षि कृत्पद्मगेः नमस्ते महालक्ष्मि कोलापुरेशी नमः शङ्खचक्रभयाभीष्टहस्ते नमः त्र्यम्बके गौरिपद्मासनस्ते नमः स्वर्णवर्णप्रसन्ने शरण्ये नमस्ते महालक्ष्मि कोलापुरेशी इदं स्तोत्ररत्नं कृतं सर्वदेवेर्हृदि त्वां समाधाय लक्ष्यैष्ठगम्य पठे नित्यमेष व्रजत्याशुलक्ष्मि सविद्यां च सत्यं भवेत्प्रसादाद्